ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ శ్రీ మాతృ నమ స్తోత్రం ఈ స్తోత్రం దుర్గాదేవిని స్థుతిస్తూ శ్రీ బ్రహ్మదేవించే చెప్పబడింది ప్రతి మంగళవారం లేదా శుక్రవారాలు నిర్దిష్ట సమయాల్లో భక్తితో నియమిత కాలం పఠించాలి లేదా వినాలి దీని ద్వారా సర్వకార్యాలలో విజయం లభిస్తుంది ఐశ్వర్యం లభిస్తుంది కీర్తి లభిస్తుంది మోక్షం లభిస్తుంది అని పెద్దలు చెప్తున్నారు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు పెట్టాను వాటిని విని భగవంతుని పూర్వకలు పాటలు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ సర్వ మంగళా స్తోత్ర బ్రహ్మ వాచ दुर्गे शिवे अभये माये नारायणि सनातनी जये मे मङ्गलं देहि नमस्ते सर्वमङ्गळे दैत्यनाशार्थवचनो दकारः परिकेतितः उकारो वाचको वेदसम्मतः रेफो रोगग्नवचनो गश्च पापघ्नवाचकः यशत्रुघ्नवचनश्च अकारः हरिकीर्तितः स्मृत्युक्तिस्मरणादश्च एते नश्यन्ति निश्चितम् अतो दुर्गा हरे शक्तिर्हरिणा हरिकीर्तिता विपत्तिवाचको दुर्गश्च अकारो नाशवाचकः दुर्गं नश्यति यानित्यं सा च दुर्गा प्रकीर्तिता दुर्गो अप्याकारो नाशवाचकः नाशपुरा तेन बुधैर्दुर्गा प्रकीर्तिता षष्ठकल्याणवचन इकारोत्कृष्टवाचकः समूहवाचकश्चैव वाकारो दातृवाचकः श्रेयः सङ्खोत्कृष्टदात्री शिवा तेन प्रकीर्तिता शिवराशिर्मूर्तिमती शिवा तेन प्रकीर्तिता शिवो हि मोक्षवचनश्च अकारो दातृवाचकः स्वयं निर्वाणदात्री या सा शिवा परिकीर्तिता अभयोभयनाशोक्तश्च अकारो प्रदात्यभयं सद्यः सा अभया परिकीर्तिता राजश्रीवचनो माश्च याश्च प्रापणवाचकः तां प्रापयति या नित्यं सा मायापरिकीर्तिता माश्च मोक्षार्थवचनो याश्च प्रापणवाचकः तं प्रापयति या सद्यः सा मायापरिकीर्तिता नारायणार्थाङ्गभूता तेन तुल्या च तेजसा सदा तस्य शरीरस्था तेन नारायणी स्मृता निर्गुणश्च नित्यस्य वाचकश्च सनातनः सदा नित्या निर्गुणा या कीर्तिता सा सनातनी जयः कल्याणवचनो आकारो दातृवाचकः जयं ददाति या नित्यं सा जया परिकीर्तिता सर्वमङ्गलशब्दश्च सम्पूर्णैश्वर्यवाचकः अकारो धातृवचनस्तद्धात्री सर्वमङ्गला नामाष्टकमिदं सारं नामार्थसह संयुतं नारायणेन यद्दत्तं ब्रह्मणेनाभिपङ्कजे तस्मै दत्त्वा निद्रितश्च बभूव जगतां पतिः मधुकैटभौ दुर्दान्तौ ब्रह्माणम् हन्तुमुद्यतौ स्तोत्राणानेन स ब्रह्म स्तुतिं नत्वा चकारः साक्षात् स्तुता तदा दुर्गा ब्रह्मणे कवचम् ददौ इति ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे सप्तविंशोऽध्याये ब्रह्मकृतसर्वमङ्गलास्तोत्रम् यदक्षरपदभ्रष्टं मात्राहीनं हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तु ते सर्वं श्रीशिवार्पणं